संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम सप्तमी विभक्ति के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में भी उसी के बारे में और जानकारी प्राप्त करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां स्वागतम्। पूर्वतन पाठे अनेकेषां शब्दानां सप्तमी विभक्ति रूपाणि कथं भवन्ति इति ज्ञातवन्तः, तेषां विषये अभ्यासमपि कृतवन्तः। इदानीम् आरम्भे स्मरणार्थं भवन्तः कानिचित् वाक्यानि वदन्तु यत्र सप्तमी विभक्तेः रूपं प्रयुक्तं भवेत्। भवान् आरम्भं करोतु। वृक्षे फलानि सन्ति। एतस्मिन् हस्ते 5 अङ्गुल्यः सन्ति। उत्तमम्। गृहे अनुजः अस्ति। मम गृहे 5 जनाः स्मः। अहं ग्रन्थालये पुस्तकं पठामि। गोशालायां गावः सन्ति। समीचीनम्। बेङ्गळूरुनगरे रामः वसति। मृगालये बहवः प्राणिनः सन्ति। इदानीं पुनरपि वाक्यानि वदन्तु तत्र सप्तमी विभक्तेः बहुवचनरूपं प्रयुक्तं भवेत्। यथा अरण्येषु ऋषयः निवसन्ति, जनाः ग्रामेषु वासं कुर्वन्ति। पुष्पेषु मधूनि सन्ति। नदीषु जलचराः वसन्ति। समीचीनम्। उपनिषत्सु आत्मनः विषयः प्रतिपादितः अस्ति। वेदेषु विज्ञानम् अपि अस्ति। मृगालयेषु गजाः सन्ति। बहुषु राष्ट्रेषु संस्कृतसम्भाषणं नास्ति। सत्यं, बहुषु राष्ट्रेषु संस्कृतसम्भाषणं नास्ति, करणीयं, तत्रापि प्रचारः करणीयः। सप्तमी विभक्ति बहुवचन रूप के अंत में प्रायः शु सुनाई देता है, जैसे ग्रामेषु, नगरेषु, गिरिषु इत्यादि। कई शब्दों के अंत में सु सुनाई देता है, जैसे लतासु, मालासु आदि। संस्कृते बहवः श्लोकाः सन्ति यत्र सप्तमी विभक्तेः रूपाणि एव बहुवारं प्रयुक्तानि भवन्ति। वयम् इदानीम् एकं श्लोकं शृणुमः। उत्सवे व्यसने चैव दुर्भिक्षे शत्रुविप्लवे राजद्वारे श्मशाने च यस्तिष्ठति स बान्धवः। राजद्वारे श्मशाने च यस्तिष्ठति स बान्धवः। उत्सवे व्यसने चैव दुर्भिक्षे शत्रुविप्लवे राजद्वारे श्मशाने च यस्तिष्ठति स बान्धवः। राजद्वारे श्मशाने च यस्तिष्ठति स बान्धवः। पश्यन्तु, अस्मिन् पद्ये बहूनि सप्तमी विभक्ति रूपाणि प्रयुक्तानि सन्ति। तानि कानि क्रमशः वदन्तु। उत्सवे व्यसने दुर्भिक्षे शत्रुविप्लवे राजद्वारे श्मशाने। वास्तविकः बान्धवः कः इति अस्मिन् श्लोके उक्तमस्ति। सः वास्तविकः बान्धवः यः उत्सवसमये अस्माभिः सह तिष्ठति, कष्टकालेपि तिष्ठति, दुर्भिक्षसमयेपि सहैव भवति, शत्रूणाम् आक्रमणं यदा भवति तदानीमपि अस्माभिः सह तिष्ठति, राजद्वारे एवमेव अन्ते श्मशानं यदा गम्यते तदानीमपि यः पार्श्वे तिष्ठति सः एव वास्तविकः बान्धवः। अस्मिन् पद्ये कथं सप्तमी विभक्ति रूपाणि प्रयुक्तानि इति भवन्तः ज्ञातवन्तः।
एतादृश श्लोकान् भवन्तः अपि जानीयुः। भवतां मध्ये कोऽपि एकं श्लोकं वदति वा यत्र सप्तमी विभक्ति रूपाणि सन्ति? कः वदति? अहं वदामि। उत्तमं, वदतु। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे साधवो नहि सर्वत्र चन्दनं न वने वने। उत्तमं। शैले शैले न माणिक्यं मौक्तिकं न गजे गजे चन्दनं न वने वने। उत्तमम्। एतानि सर्वाणि सप्तमी विभक्ति रूपाणि सन्ति। एतावता सप्तमी विभक्तेः रूपाणि ज्ञातवन्तः। कुत्र तस्याः प्रयोगः भवति इत्यपि भवन्तः जानन्ति। आधारस्य सप्तमी विभक्तिः भवति। आधारः एव अधिकरणम्, अधिकरणस्य सप्तमी विभक्तिः भवति। यथा हस्ते दण्डः अस्ति, दण्डस्य आधारः हस्तः अस्ति, अतः सप्तमी विभक्तिः हस्ते दण्डः अस्ति। अन्यविध वाक्यरचना अपि अस्ति। यथा मम संस्कृते रुचिः अस्ति। मम संस्कृते रुचिः अस्ति, संस्कृत विषये रुचिः अस्ति इत्यर्थः। मम रुचेः आधारः, विषयरूपः आधारः संस्कृतम् अस्ति, अतः तस्यापि सप्तमी विभक्तिः अस्ति। एषा विषयसप्तमी इति कथ्यते। इदानीम् एतादृशानि अन्यानि वाक्यानि भवद्भिः वक्तव्यानि। यथा तस्य संगीते आसक्तिः अस्ति। वदतु। गोविन्दस्य यक्षगाने प्रीतिः अस्ति। मम तर्कशास्त्रे अतीव रुचिः वर्तते। मम गुरौ श्रद्धा अस्ति। मम पुस्तकपठने आसक्तिः अस्ति। समीचीनम्। मम प्रवासे आसक्तिः वर्तते। मम वेदे रुचिः अस्ति। सर्वे जनाः समाजसेवायाम् उत्सुकाः सन्ति। तस्य चित्रकलायाम् अतीव प्रीतिः वर्तते। उत्तमम्। अजेयस्य भोजने रुचिः अस्ति। ओहो, अजयस्य भोजने रुचिः। उत्तमम्। प्रीतिः, आसक्तिः, श्रद्धा, अनुरागः इत्यादि शब्दानां प्रयोगं प्रायः एतादृश अवसरेषु कुर्मः। संस्कृते प्रीतिः, गुरौ भक्तिः इत्यादीनि वाक्यानि वदामः। इदानीम् अन्यमपि सन्दर्भं जानीमः। एतादृशानि वाक्यानि भवन्तः जानन्ति एव। यथा पठन्तु। पूर्वतन पाठे वयम् एतादृशवाक्यानाम् अभ्यासं कृतवन्तः। पाण्डवानां युधिष्ठिरः ज्येष्ठः। अत्र षष्ठी विभक्तिः भवति इति वयं ज्ञातवन्तः। निर्धारणे षष्ठी विभक्तिः, अस्मिन् एव अर्थे सप्तमी विभक्तिः अपि भवति। अतः एतदेव वाक्यम् एवं वक्तुं शक्यते, पाण्डवेषु युधिष्ठिरः ज्येष्ठः। कथं वदामः? एवमेव ऋतुषु वसन्तः सुखदायकः, कविषु कालिदासः श्रेष्ठः
इत्यादीनि वाक्यानि वदामः। इदानीं भवन्तः कानिचित् वाक्यानि वदन्तु। राष्ट्रपुरुषेषु विवेकानन्दः उत्तमः। उत्तमम्। नदीषु गंगा नदी पूज्या। समीचीनम्। वानरेषु हनुमान् बलवान्। पाण्डवेषु भीमः बलिष्ठः। वृक्षेषु श्रीगन्धवृक्षः मूल्यवान्। धेनुषु कामधेनुः पूज्या। राजसु अशोकः श्रेष्ठः। देशेषु भारतदेशः श्रेष्ठः। बहु समीचीनम्। निर्धारणार्थे सप्तमी विभक्तेः प्रयोगः यत्र कृतः अस्ति तादृशाः बहवः श्लोकाः अपि उपलभ्यन्ते। वयम् इदानीम् एकं श्लोकं शृणुमः। पुष्पेषु चम्पा नगरीषु लङ्का नदीषु गङ्गा नृवरेषु रामः रामासुरम्भा पुरुषेषु विष्णुः काव्येषु माघः कविकालिदासः पुष्पेषु चम्पा नगरीषु लङ्का नदीषु गङ्गा नृवरेषु रामः रामासुरम्भा पुरुषेषु विष्णुः काव्येषु माघः कविकालिदासः। एतस्मिन् श्लोके एतादृशाः बहवः प्रयोगाः सन्ति। पुष्पेषु चम्पा, सर्वेषु पुष्पेषु चम्पा पुष्पम् उत्तमम् इत्यर्थः। नगरीषु लङ्का, सर्वासु नगरीषु लङ्का नगरी अतीव सुंदरी नगरी। नदीषु गंगा श्रेष्ठा इत्यर्थः। नृवरेषु रामः, सर्वेषु मनुष्येषु पुरुषोत्तमः कः? श्रीरामचन्द्रः सः। रामासु रंभा, सुंदरीषु अत्यन्तं सुंदरी का? रंभा। पुरुषेषु विष्णुः, सर्वेषु पुरुषेषु विष्णुः अत्यन्तं श्रेष्ठः। काव्येषु माघः, शिशुपालवध काव्यम् अत्यन्तं समीचीनम्। कवि कालिदासः, कविषु सर्वोत्कृष्टः कविः कः? कालिदासः। अत्र सर्वत्र निर्धारणे सप्तमी इत्यस्य प्रयोगः द्रष्टुं शक्यः। केषाञ्चित् क्रियापदानां प्रयोगे अपि सप्तमी विभक्तिः भवति। यथा स्निह्यति, स्नेहं दर्शयति इत्यर्थः। एतस्य प्रयोगं कुर्मः चेत् तदानीं सप्तमी विभक्तेः प्रयोगः भवति। यथा तिलकः, तिलकः श्रीवत्से स्निह्यति, श्रीवत्सः मंजुनाथे स्निह्यति। सत्यं? श्रीवत्सः मंजुनाथे स्निह्यति। पिता पुत्रे स्निह्यति। गोविंदः सुंदरेशे स्निह्यति। राधा सीतायां स्निह्यति। अहं मित्रे स्निह्यामि। एतादृशानि वाक्यानि भवन्ति। इदानीं भवन्तः कानिचित् वाक्यानि वदन्तु यत्र स्निह्यति इत्यस्य प्रयोगः भवेत्। रावणः रामे न स्निह्यति। भीमः अर्जुने स्निह्यति। अहं सज्जने स्निह्यामि। त्वं मयि स्निह्यसि। श्रीवत्सः वत्से स्निह्यति। गुरुः शिष्ये स्निह्यति। अहं शिशौ स्निह्यामि। समीचीनम्। वाजपेयी अड्वाणी महोदये स्निह्यति।
समीचीनम्। इदानीं कोष्टकस्य साहाय्येन सप्तमी बहुवचनरूपैः सह एतस्य क्रियापदस्य अभ्यासं कुर्मः। यथा जननी पुत्रेषु स्निह्यति, एवं क्रमेण वाक्यानि वक्तव्यानि। अहं दर्शयामि, भवन्तः वदन्तु। वदन्तु। जननी पुत्रेषु स्निह्यति, श्रीरामः प्रजासु स्निह्यति, भगिनी भ्रातृषु स्निह्यति, सज्जनः सर्वेषु स्निह्यति, पिता पुत्रेषु स्निह्यति। स्निह्यति क्रियापद का प्रयोग करते समय सप्तमी विभक्ति का प्रयोग होता है, जैसे माता पुत्रे स्निह्यति। श्रुतिर्विभिन्ना स्मृतयश्च भिन्नाः, नैको ऋषिर्यस्य वचः प्रमाणम्। श्रुतिर्विभिन्ना स्मृतयश्च भिन्नाः, नैको ऋषिर्यस्य वचः प्रमाणम्। धर्मस्य तत्त्वं निहितं गुहायां, धर्मस्य तत्त्वं निहितं गुहायां, महाजनो येन गतः स पन्थाः, महाजनो येन गतः स पन्थाः, महाजनो येन गतः स पन्थाः। श्रुतिर्विभिन्ना स्मृतयश्च भिन्नाः, नैको ऋषिर्यस्य वचः प्रमाणम्। धर्मस्य तत्त्वं निहितं गुहायां, महाजनो येन गतः स पन्थाः, महाजनो येन गतः स पन्थाः, महाजनो येन गतः स पन्थाः। सुभाषितस्य अर्थः एवम् अस्ति। अस्माभिः धर्माचरणं करणीयं, सन्मार्गेण गन्तव्यम् इति सर्वे वदन्ति, किन्तु धर्मः नाम कः इति जिज्ञासा उत्पन्ना भवति। यद्यपि वेदादयः ग्रन्थाः सन्ति, परन्तु श्रुतिः विभिन्ना। वेदोपि एकः न, चत्वारः वेदाः सन्ति। चतुर्षु वेदेषु भिन्नाः विषयाः उक्ताः भवन्ति। स्मृतीनाम् अनुसरणं कुर्मः इत्युक्ते स्मृतयः अपि अनेकाः सन्ति। मनुस्मृतिः, याज्ञवल्क्यस्मृतिः इत्यादयः अनेकाः स्मृतयः सन्ति। कथं तासाम् अनुसरणं करणीयम्? तर्हि कस्यचित् महर्षेः वचनम् अनुसरामः इत्युक्ते तादृशः अपि एकः ऋषिः नास्ति, बहवः ऋषयः सन्ति। कस्य वचनम् अनुसरणीयम्? एवं धर्मस्य तत्त्वं सर्वं गुहायां निहितम् इव दृष्टिगोचरं न भवति।
अस्पष्टम् अस्ति। एवं सति कथम् अस्माभिः व्यवहारः करणीयः इति चेत् महाजनो येन गतः सः पन्थाः। अस्माभिः तद्विषये चिन्तनं न करणीयं। महापुरुषाः ये सन्ति ते येन मार्गेण गतवन्तः तस्य मार्गस्य अनुसरणम् अस्माभिः करणीयम्। तेन धर्मः आचरितः भवति। श्रीरामः केन मार्गेण गतवान्, युधिष्ठिरः केन मार्गेण गतवान्, तादृशमार्गं वयं यदि अनुसरामः तर्हि निश्चयेनापि धर्माचरणं कृतं भवति इति सुभाषितकारः अत्यन्तं सुन्दरतया निरूपितवान् अस्ति। सुभाषित का अर्थ श्रुति, स्मृति इत्यादि अनेक हैं, जैसे मनुस्मृति, पराशर स्मृति, याज्ञवल्क्य स्मृति इत्यादि। ऋषि भी अनेक हैं, किसी एक ऋषि के ही वचनों को प्रमाण स्वरूप लिया जाना भी कठिन है। इस प्रकार धर्म के तत्व अस्पष्ट दिखाई पड़ता है, जैसे वह किसी गुफा में कैद हो। अतः सुभाषितकार कहते हैं कि महापुरुषों द्वारा अपनाया गया मार्ग ही अनुकरण योग्य होता है। इसी में हमारी उन्नति निहित है। महाभारतस्य काचित् कथा। पाण्डवाः द्यूते पराजिताः आसन्। अरण्यं गत्वा तत्र स्थित्वा ते वासं कुर्वन्तः आसन्। कदाचित् भगवान् श्रीकृष्णः पाण्डवानां दर्शनाय अरण्यम् आगतवान्। श्रीकृष्णं दृष्टवतां पाण्डवानाम् अत्यन्तं सन्तोषः जातः। ते तं स्वागतीकृतवन्तः। श्रीकृष्णः कुशलप्रश्नं कृतवान्। विशेषतया द्रौपद्या सह विस्तरेण सह वार्तालापं कृतवान्। किञ्चित् कालानन्तरं सः द्रौपदीम् उक्तवान्, मम स्नानं न समाप्तं, स्नानं कर्तुम् इच्छामि, किञ्चित् जलम् उष्णीकरोतु इति। द्रौपदी अस्तु इत्युक्त्वा अन्तः गतवती। चुल्लेः उपरि पात्रं स्थापितवती। शीतलजलेन पात्रं पूरितवती। चुल्लेः अन्तः काष्ठानि संस्थाप्य अग्निं ज्वालितवती। कश्चन कालः अतीतः। द्रौपदी पात्रसमीपं गत्वा जलं स्पृष्टवती। अहो आश्चर्यं, जलम् इदानीमपि शीतलम् एव अस्ति। द्रौपदी अग्निम् अधिकं कृतवती, अन्यस्मिन् कार्ये व्यापृता अभवत्। अर्धघण्टानन्तरं पुनः गत्वा पश्यति, अहो आश्चर्यम्, इदानीमपि जलं शीतलमेव अस्ति। तस्याः आश्चर्यम् अभवत्। किमिदम् इति उच्चैः उक्तवती अपि। सर्वेपि पाण्डवाः कुतूहलेन तत्र गतवन्तः। भीमः पात्रे हस्तं संस्थाप्य दृष्टवान्, जलं शीतलमेव अस्ति। तदा श्रीकृष्णः अपि तत्र गतवान्। भीमः उक्तवान्, किमिदम् आश्चर्यं, बहुकालः अतीतः, अग्निः ज्वलति किन्तु जलम् उष्णमेव न भवति इति। तदा श्रीकृष्णः भीमम् उक्तवान्, तत् जलं सर्वं निष्कासयतु इति। भीमः जलं सर्वं निष्कासितवान्। पात्रस्य अधोभागे दृष्टवान्, तत्र कश्चन मण्डूकः अस्ति। सर्वे आश्चर्यम् अनुभूतवन्तः, कृष्णस्य मुखं दृष्टवन्तः। तदा हसन् कृष्णः उक्तवान्,
सः मण्डूकः मां प्रार्थितवान्, भोः भगवन् कृष्ण मां रक्षतु इति प्रार्थितवान्। अतः अहं चिन्तितवान्, यदि जलम् उष्णं भवति मण्डूकः प्राणान् त्यजति, तदर्थम् अहमेव जलं यथा उष्णं न भवेत् तथा कृतवान् इति। श्रीकृष्णस्य वचनं श्रुत्वा सर्वे विस्मिताः जाताः। युधिष्ठिरः उक्तवान्, भगवन् भवान् कीदृशः कृपालुः, विद्यमाने भवति अस्माकं का चिन्ता इति। कथायाः अर्थं ज्ञातवन्तः खलु? धन्यवादः। नमो नमः। इसी के साथ ये पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।